उर्वारकविबन्धनात् मृत्योर्वक्षोर्धात् स्वाहा ओम हां शं सा ओम भूर्भुवस्वस्त्रयं मगं जामे सुगन्धिं पुष्यवर्धनम् उर्वारकविबन्धनात् मृत्योर्वक्षोर्धात् स्वाहा ओम हां शं सा ओम भूर्भुवस्वस्त्रयं मगं जामे सुगन्धिं पुष्यवर्धनम् उर्वारकविबन्धनाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा तन्नो हनुमत् प्रचोदयात् स्वाहा आञ्जनेयाय नमः मृत्युञ्जय ओम भूर्भुवस्वस्त्रयं मगं जामे सुगन्धिं पुष्टिवर्धनम् उर्वारकमिव बन्धनात् मृत्योर्वक्षयो गन्धिं पुष्टिवर्धनम् उर्वारकमिव बन्धनात् मृत्योर्वक्षयोर्धात् ओम हां शं सा ओम भूर्भुवस्वस्त्रयं मगं जामे इदं नमः ओम भुजंगाय विद्महे चक्षुश्रवणाय धीमहि तन्नः सर्प प्रचोदयात् स्वाहा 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 सुब्रह्मण्येश्वराय नमः कात्यायनाय कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा कात्यायनाय विद्महे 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 कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा మల్కాపూర్ నుంచి వచ్చింది అవసరం ఉంటే చాయలు టిఫిన్లు నేను అరేంజ్ చేస్తా అదే అక్క ఇవాళ ఉంటే కొన్ని జాగా తీసుకొని కాకుండా లేకపోయినా రాగా మొత్తం ఇప్పుడు 9 దాకా మొత్తం ఇప్పుడు కాదు ఇలా నోట్లతో అలంకారం చేసినావు అమ్మవారు